ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद कमलकमलादयप्रसीदप्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमला श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ले कमलादय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलादय प्रसीद प्रसीद श्रीं ह्रीं श्रीं श्रीं ह्रीं श्रीं कमले कमल प्रसीद प्रसीदप्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमल प्रसीद प्रसीदप्रसीद श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं श्रीं ह्रीं श्रीं महा प्रसीद प्रसीदप्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद कमलकमलालयप्रसीदप्रसीद श्रीं ह्रीं श्रीं ह्रीं श्रीं कमल प्रसीद प्रसीदप्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमल प्रसीद प्रसीदप्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमलकमलालयप्रसीदप्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसीद प्रसीदप्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमल प्रसीद प्रसीदप्रसीद श्रीं ह्रीं श्रीं श्रीं कमले कमलादय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमल कमलादय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसीद कमलकमलादयप्रसीदप्रसीद श्रीं ह्रीं श्रीं